हरिः ॐ। बृहस्पते अति अदर्जो अरेहाद्युमद्विभातिक्रतुमज्जनेघु जद्दीदयच्छवसरेत प्रजात तदस्मा सुद्रविडन्धेहि चित्रम् बालार्कप्रभमिन्द्रनीलजटिलं भस्माङ्गरागोज्ज्वलं शान्तं नादविलीनचित्तपवनं शार्दूलचरमाम्बरं ब्रह्मज्ञैः सनकादिभिः परिवृतं सिद्धैः समाराधितं दत्तात्रेयमुपास्महे हृदिमुदां ध्येयं सदा योगिभिः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे चरणकमलेभ्यो नमः। चन्दनं समर्पयामि। त्वां गन्धर्वा अखडौस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजा विद्वान्यक्ष्मादमुच्यत। चन्दनं समर्पयामि। चन्दनस्योपरि अक्षतां समर्पयामि। नाभिर्मे चित्तं विज्ञानं वायुर्मे पचितिर्भसत आनन्दनन्दावाण्डौ मे भगः सौभाग्यं वसः जङ्घाभ्यां पद्भ्यां धर्मोऽस्मि विशिराजा प्रतिष्ठितः। हरिद्रादि सकल सौभाग्य मांगलिक द्रव्याणि समर्पयामि। ऋतुकालोद्भव पुष्पाणि समर्पयामि। जा अहरज्जमदग्नि श्रद्धायै मेधायै कामायेन्द्रियाय ता अहं प्रतिगृह्णामि जशसा च भगेन च। ऋतुकालोद्भव पुष्पाणि समर्पयामि। सायंकाले नैवेद्यः।